प्यारे भक्तों, शिव शक्ति के द्वारा संसार में सभी प्रकार के सुखों को प्राप्त किया जा सकता है। आज हम आपको शिव शक्ति भगवान को प्रसन्न करने के लिए एक ऐसा छोटा सा मंत्र सुनाने वाले हैं जिसके जप से ही भगवान भोलेनाथ और माता पार्वती प्रसन्न होकर आप पर अपनी कृपा बनाए रखेंगे। यदि आपके जीवन में इस समय उथल पुथल चल रहा है, आपका कोई भी कार्य पूरा नहीं हो पा रहा, आप आर्थिक संकट से परेशान हैं, जीवन में अच्छा समय नहीं चल रहा या फिर घर में सदा कलेश बना रहता है, ऐसी सभी परेशानियों के लिए यह मंत्र लाभकारी है। हिंदू धर्मशास्त्रों में कहा गया है कि यदि शिव शक्ति एक बार किसी व्यक्ति पर प्रसन्न होकर अपनी कृपा रख दे तो उस व्यक्ति का कभी बुरा समय नहीं चलता। इसलिए आपको आज इस मंत्र का जाप केवल 108 बार करना है। 108 बार इस मंत्र का जाप करते ही स्वयं आपके सामने सभी प्रकार के सुख आ जाएंगे। और यदि किसी कारण से आप इस मंत्र का जाप करने में असमर्थ हैं तो आप इस मंत्र को केवल 21 बार सुन सकते हैं। 21 बार इस मंत्र को सुनने से भी आपको वही लाभ प्राप्त होगा जो मंत्र को जप करने से प्राप्त होता है। तो चलिए इस मंत्र की शुरुआत करते हैं। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मंगलं कुरु मम परिवारं च
मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु।
सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुब्रह्मण्यं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुबृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च
मम बालाञ्च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुवृणं कुरुतु।
सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च
मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु।
सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च
मम बालाञ्च भविष्यं सुगृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालाञ्च भविष्यं सुगृणं कुरुतु।
सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च
मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुब्रह्मण्यं करोतु।
सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालां च भविष्यं सुवृणं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च
मम बालान् च भविष्यं सुवृणं कुरुतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृण्यं करोतु। सर्वं मङ्गलं कुरु मम परिवारं च मम बालान् च भविष्यं सुवृणं कुरुतु।